वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीम्। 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 वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढं शूलधरां
शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां
शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां रुषारूढां शूलधरां शैलपुत्री यशस्विनीं